अच्युताय अच्युताय नमः अनंताय नमः गोविंदाय नमः
ఇంకోటి తీసుకుని ఒక్కటి తీసుకోండి 5 दैत्यं बरहेषि प्रोक्षं न पुरुषं जातमकृतः ब्रह्म विष्णु महेशानां निर्मितं ब्रह्मसूत्रं गृहाण भगवन् विष्णु सर्वेष्टफलदो भव सांग सपरिवार समेत श्री रमा सहित सत्यनारायण स्वामिने नमः यज्ञोपवीतं समर्पयामि ओम गन्धं तस्माज्जिगापतये नमः सिंहे पूजयामि अनघाय नमः धनुनी पूजयामि जनार्दनाय नमः गुरु पूजयामि विष्णुरस्वसे नमः कटिं पूजयामि पद्मनाभाय नमः नाभि पूजयामि कुक्षिस्थाखिलभुवनाय नमः उदरं पूजयामि लक्ष्मी वक्षस्थ अमृतां शुभवाय नमः भागवाय नमः शेषबिन्दुवाय नमः सुरेश्वराय नमः वरदाय नमः जगत्सर्वाय नमः सत्यधर्मपराक्रमाय नमः पराक्रमाय नमः भूतभव्य भवन्नाथाय नमः पावनाय नमः आनन्दाय नमः कामज्ञाय नमः कामकृताय नमः कान्ताय नमः कामाय नमः कामप्रदाय नमः प्रभवाय नमः युगादिकृताय नमः युगार्ताय नमः नैकमाय नमः महाजनाय नमः मधुष्याय नमः व्यक्तरूपाय नमः शास्त्रजिते नमः अनन्तजिते नमः इष्टाय नमः विशिष्टाय नमः सदाय नमः क्षराय नमः विज्ञात्राय नमः सहस्राय नमः धात्राय नमः प्रदक्षिणाय नमः लाभस्त्रेवाय नमः सप्तस्याय नमः दुर्वासनाय नमः सिंहाय नमः भूतमहेश्वराय नमः आदिदेवाय नमः महादेवाय नमः देवेशाय नमः दैवभूतगुरवे नमः उत्तराय नमः गोपदाय नमः गोप्राय नमः ज्ञानगम्याय नमः पुरातनाय नमः शरीरपते नमः भोक्त्राय नमः कवीन्द्राय नमः पुरुदक्षिणाय नमः सोमाय नमः अमृताय नमः सोमाय नमः पुरुजिताय नमः पुरुषोत्तमाय नमः विनयाय नमः जयाय नमः सच्चिदाय नमः दादाय नमः सार्वनामदे नमः जीवाय नमः नैलाय नमः साक्षिणाय नमः मुकुन्दाय नमः विक्रमाय नमः वरदाय नमः अनन्तात्माय नमः महोदधि शयाय नमः व्यक्ताय नमः गतवन्ताय नमः सदाननाय नमः एकस्मै नमः नैकस्मै नमः स्तवाय नमः काय नमः कस्मै नमः यस्मै नमः तस्मै नमः पदमोत्तमाय नमः लोकनाथाय नमः लोकनाथाय नमः माधवाय नमः पंकजोत्सवाय नमः सुवर्णवर्णाय नमः महेमांगाय नमः वरांगदाय नमः चन्द्रांगदाय नमः वीरघ्नाय नमः विषमाय नमः शून्याय नमः रुद्राश्रयाय नमः अचलाय नमः चलाय नमः अमानिने नमः मानदाय नमः मान्याय नमः लोकस्वामिने नमः लोकदृष्टाय नमः सुमेधाय नमः मेधाय नमः धन्याय नमः सत्याय नमः विमुक्ताय नमः विजयाय नमः सर्वभूताय नमः श्रद्धाय नमः विभूताय नमः सर्वे नमः परमात्माय नमः वाचाय नमः पद्मालयाय नमः पद्माय नमः सुजय नमः स्वाहा कामाक्षी नमः क्रोधसंभवाय नमः अनुग्रहप्रदाय नमः बुद्धाय नमः अनघाय नमः हरिवल्लभाय नमः अशोकाय नमः मृताय नमः दीप्ताय नमः लोकशोकविनाशिने नमः धर्मनिलयाय नमः इंदिराय नमः शीतलाय नमः आभास्कराय नमः निर्मलयाय नमः वरारोहाय नमः विष्णुये नमः वसुन्धराय नमः दारांगाय नमः हरिये नमः अयमपार्थे नमः धनधान्यकर्त्रे नमः सिद्धये नमः श्रेणुसौम्याय नमः शुभप्रदाय नमः प्रवेशमङ्गलानन्दाय नमः वरलक्ष्मी नमः समर्पयामि अनुसापितानं स्वीकरामि समर्पयामि स्तोत्रायामि वादमुच्चारयामि समर्पयामि ओय मुच्चार చెప్పండి वरदायकं नारायणं अजं परं दुर्गमे
శాంతం పడుకోరా చెవులు కూడా ఆడించు చెవులు కూడా ఆడించరా ఒరే ఎక్సర్సైజ్ కాదు కానీ కళ్ళజోడు తీసి చెవులు ఆడించరా నేలకి సత్యనారాయణ స్వామి వారి మహోత్సవం సందర్భంగా బ్రహ్మశ్రీ कर्म
कर्मणि सुकृतस्य लोके दधाति स्योनं मे सहपत्या करोमीत्याह आत्मनश्च युजमानस्य चानात्यै सन्ताय समायुषा संसृजयेत्याह आशिषमेवैतामाशास्ते पूर्णपात्रे अन्ततो नुष्टुभा चतुष्पद्वा एतच्छन्दः प्रतिष्ठितम् पत्नी पूर्णपात्रे भवति अस्मिन् लोके प्रतिष्ठानीति अस्मिन्नेव लोके प्रतिष्ठति अथो वाग्वा अनुष्टुभ वाङ्मिथुनम् आपोरेतः प्रजननम् एतस्मात् वै मिथुनात् विद्योतमानस्तनयनुवर्षति रेतः सिञ्चन् प्रजाः प्रजनयन् यद्वै यज्ञस्य ब्रह्मणा युज्यते ब्रह्मणा वै तस्य विमोकः अद्भिः शान्तिः विमुक्तं वा एतैर्योक्तं ब्रह्मणा आदायेन पत्नी सहाव उपगृह्णीते शान्ति अञ्जलौ पूर्णपात्रमानयति प्रेत एवास्यां प्रजां दधाति प्रजया हि मनुष्यः पूर्णः मुखं विमृष्टे अवभृतस्यैव रूपं कृत्वा तिष्ठति सूर्यो देवः देवो दिविषद्भ्यः दिविषद्भ्यो धाता दिविषद्भ्य इति दिविषद्भ्यः धाता क्षत्राय वायुः वायुः प्रजाभ्यः इति प्राजाभ्यः बृहस्पतिस्त्वा प्रजापतये प्रजापतये ज्योतिष्पति प्रजापतय इति प्रजापतये ज्योतिष्पतिं जुहोतु जुहोतु यस्यास्ते हरितो गर्भः अथो योनिः योनिर्हिरण्यैः अङ्गान्यः कृता यस्यैता देवैः समजीगममित्यजीगमम् वर्तनवर्तय निवर्तन निवर्तनेति निवर्तन इन्द्रनर्दबुध भूम्याश्च तस्रः प्रतिशस्ताभिः वर्तया पुनः विनत्मितकरीं योनिं विगवीन्यौ विमातरं पुत्रं गर्भं च जरायु च बहिस्ते अस्तु बालिति विश्वरूपः इत्युरुद्रप्सः विश्वरूप इति विश्वरूपः पवमानो धीरः आनन्दगर्भम् एकपदी द्विपदी द्विपदी त्रिपदी त्रिपदी चतुष्पदी चतुष्पदी पंचपदी पंचपदी षट्पदी षट्पदी सप्तपदी सप्तपद्यष्टापदी अष्टापदी भुवना भुवनानो प्रथता स्वाहा यज्ञं मिमिक्षता कृतान्नः हरिमभिर्हरिमभिः धिषीयरेतो रेतो धिषीयेति शीयेतीति धिषीयेत्याह हेति धिषीयेत्याह हेतीत्याह सोमः सोम आहेतीत्याह सोमः सोमो वै सोम आहाह सोमो वै सोमः सोमो वै रेतो धा वै सोमः सोमो वै रेतो धा वै रेतो धास्तेन तेन रेतो धा वै रेतो धास्तेन तेन रेतो धास्तेनैवैव तेन रेतो धास्तेनैव तेनैव तेनैव रेतो रेत एव तेनैव रेतः रेतो रेत एवैव रेत आत्मन्नात्मन्
रेत एवैव रेत आत्मन् रेत आत्मन्नात्मन् रेतो रेत आत्मन् धत्ते धत्त आत्मन् रेतो रेत आत्मन् धत्ते धत्ते धत्त आत्मन्नात्मन् धत्ते त्वष्टुस्त्वष्टुर्धत्त आकागो रूपं पुषेयं पुषेयगो रूपं पुषेयमितीति पुषेयगो रूपं पुषेयमिति पुषेयं पुषेयमित्याह हेति पुषेयं पुषेयमित्याह हेतीत्याह त्वष्टा हेतीत्याह त्वष्टा त्वष्टा वै पशूनां वै त्वष्टा वै पशूनां वै पशूनां मिथुनानां पशूनां वै पशूनां मिथुनानां पशूनां मिथुनानागो रूपकृद्रूपकृन् पशूनां मिथुनानागो रूपकृद्रूपकृन् मिथुनानागो रूपकृत्तेन तेन रूपकृन् मिथुनानागो रूपकृत्तेन तेन रूपकृद्रूपकृत्तेनैवैव तेन रूपकृद्रूपकृत्तेनैव तेनैव तेनैव रूपमो रूपमेव तेनैव रूपम् एव रूपको रूपमेवैव रूपमात्मन्नात्मन् रूपमेवैव रूपमात्मन्नात्मन् रूपको रूपमात्मन् धत्ते धत्त आत्मन् रूपको रूपमात्मन् धत्ते धत्त आत्मन्नात्मन् धत्ते देवानां तेनैव तेनैव पशूनामेव तेनैव पशूनामेवैव पशूनागो रूपं पशूनामेवैव पशूनागो रूपं पशूनागो रूपम् आत्मन्नात्मन् रूपं पशूनागो रूपमात्मन् रूपगो रूपमात्मन् धत्ते धत्त आत्मन् रूपगो रूपमात्मन् धत्ते धत्त आत्मन्नात्मन् धत्ते देवानां धत्त आत्मन्नात्मन् धत्ते देवानां धत्ते देवानां पत्नीर्देवानां धत्ते देवानां देवानां पत्नीर्देवानां पत्नीरग्निरग्निः देवानां पत्नीरग्निः पत्नीरग्निर्ग्रहपतिरग्निः पत्नीरग्निर्ग्रहपतिरग्निरग्निर्ग्रहपतिर्यज्ञस्य ग्रहपतिरग्निरग्निर्ग्रहपतिर्यज्ञस्य ग्रहपतिर्यज्ञस्य मिथुनं यज्ञस्य ग्रहपतिर्यज्ञस्य मिथुनं गृहपतिः मिथुनं यज्ञस्य मिथुनं तयोस्तयोर्मिथुनं यज्ञस्य मिथुनं तयोस्तयोरहं देवयज्ञया हन्तयोस्तयोरहं देवयज्ञया महं देवयज्ञया मिथुनेन देवयज्ञया महं देवयज्ञया मिथुनेन देवयज्ञया मिथुनेन प्रमिथुनेन देवयज्ञया मिथुनेन देवयज्ञयेति देवायज्ञया प्रमिथुनेन प्रभूयासं प्रमिथुनेन प्रभूयासं प्रभूयासमिति भूयासं प्रभूयासमिति भूयासमित्याह हेति भूयासमित्याह एतस्माद्वै प्रजापतिर्मिथुनाद्वै मिथुनात् वै मिथुनात् प्रजापतिर्मिथुनात् वै मिथुनात् प्रजापतिर्मिथुनात् प्रजापतिर्मिथुनेन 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 प्रजापतिरिति प्रजापतिः मिथुनेन प्राजायत प्रमिथुनेन प्राजायत ये देवादिविभागा देवाये दिविभागा ये दिविभागा
देवादिविभागाये दिविभागाये अंतरिक्षभागाये दिविभागाये अंतरिक्षभागाः इति दिविभागाः अंतरिक्षभागाये पृथिवीभागाये अंतरिक्षभागाये पृथिवीभागा पृथिवीभागाये पृथिवीभागा इति पृथिवीभागा यज्ञमिमन्तेत इमं यज्ञम् यज्ञमवन्तु यज्ञमिममिमं यज्ञमवन्तु यज्ञमवन्तु ते वन्तु यज्ञमवन्तु ते वन्तु त इममिमं ते वन्तु त इमम् इदं तेत इदं क्षेत्रमिदं तेत इदं क्षेत्रम् इदं क्षेत्रमिदमिदं क्षेत्रमा क्षेत्रमिदमिदं क्षेत्रमा क्षेत्रमा विशन्तु विशन्तु ते विशन्तु ते विशन्तु त इदं ते विशन्तु त इदं तेत इदं क्षेत्रमिदं तेत इदं क्षेत्रम् क्षेत्रमिदमिदं क्षेत्रमन्मनु क्षेत्रमिदमिदं क्षेत्रमनु क्षेत्रमनु विप्यनु क्षेत्रमनु विविशन्तु भक्तिर्भवन्तेरुपजायमानाः इन्द्रो रमयतु गावः पूजास्थास्मादः प्रजया सदो सृजामि राजस्पोषेण बहुला भवन्ति जम्बयः पिन्वमाना घृतञ्च देवो धीमन्तिरुपवस्सवेयम् योश्चेमै यज्ञं पृथिवी च सन्दुहाता धाता सोमेन सह वातेन वायुः शतमानं भवति शतायुः पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति
మురిపించు చేయి కందువగు మంచి బంగారు చేయి ఇందరికి అభయం మురిచు చేయి పురసతుల మాసం